ओम अस्याः चाक्षुषी विद्यायाः अहिर्बुद्ध्य ऋषि गायत्री छन्दः सूर्यो देवता चक्षुरोगनिवृत्तये विनियोग। ओम चक्षुः चक्षुः तेजः स्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् समय समय मम जातरूपं तेजो दर्शय दर्शय यथा अहम् अंधो न स्यां तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुः प्रतिरोधक दुष्कृतानि सर्वाणि निर्मूलय निर्मूलय। ओम नमः चक्षुस्तेजोधात्रे दिव्याय भास्कराय। ओम नमः करुणाकराय अमृताय। ओम नमो भगवते सूर्याय अक्षितेजसे नमः। ओम खेचराय नमः। महते नमः। रजसे नमः। तमसे नमः। असतो मा सद्गमयः तमसो मा ज्योतिर्गमयः मृत्योर्मा अमृतं गमयः। उष्णो भगवान् शुचिरूपः हंसो भगवान् शुचिरप्रतिरूपः। य इमां चक्षुष्मतिं विद्यां ब्राह्मणो नित्यम् अतीते न तस्य अक्षिरोगो भवति न तस्य कुले अन्धो भवति। अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा विद्या सिद्धिर्भवति। विश्वरूपं गृणिनं जातवेशं हिरण्मयं पुरुषं ज्योतिरूपं तपन्तं सहस्ररश्मि सतता वर्धमानं पुरः प्रजानाम् उदयत्येष सूर्यः। ओम नमो भगवते आदित्याय अक्षितेजसे अहो बन्नि स्वाहा।